केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य शृङ्गेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्यायपाठः ध्वनिपाठः। स्वागतं व्याहरामि। विषयः साहित्यदर्पणस्य प्रथमः परिच्छेदः, सप्तमः ध्वनिपाठः। मम्मटस्य काव्यलक्षणं किम्? तत्र अदोषौ शब्दार्थौ काव्यम् इति कथं भवितुं नार्हति इत्युक्ते अदोषौ शब्दार्थौ काव्यम् इत्युक्ते कः दोषः सम्भवति इति च वयं ज्ञातवन्तः। अस्माकं मनसि दृढतया सः विषयः च स्थितः। इदानीं सगुणौ शब्दार्थौ काव्यम् इत्यपि काव्यलक्षणं भवितुं नार्हति इति विश्वनाथः यद् कथयति तस्य अध्ययनम् अस्माभिः करणीयम् अस्ति। तर्हि सगुणौ इत्यस्य कः अर्थः इत्यस्माभिः आदौ ज्ञातव्यम्। गुणसहितौ शब्दार्थौ काव्यम् इत्यर्थः। गुणसहितौ इत्युक्ते गुणाः के? शौर्यादयः वा? न, शौर्यादयः तु मनुष्यस्य गुणाः भवन्ति। काव्यस्य गुणाः त्रयः आचार्यविश्वनाथेन मम्मटेन अपि उक्तं वर्तते। त्रयः गुणाः उक्ताः वर्तन्ते। के ते त्रयः गुणाः? माधुर्यम्, ओजः, प्रसादः इति। तत्र माधुर्यगुणः कः, ओजगुणः कः, प्रसादगुणः कः इति साहित्यदर्पणस्य अष्टमे परिच्छेदे विस्तररूपेण अस्माभिः पठिष्यते। इदानीं सः विषयः न आवश्यकः। तर्हि एतैः माधुर्य ओज प्रसादैः गुणैः युक्तौ शब्दार्थौ काव्यम् इति मम्मटस्य काव्यलक्षणस्य अर्थः फलितः। एवं भवति चेत् का हानिः? कथञ्चित् काव्ये गुणाः भवन्त्येव खलु, अतः सगुणौ शब्दार्थौ काव्यम् इति वक्तुं शक्यते इति चेत् न। विश्वनाथः तदेव वदति। मूलग्रन्थं पश्यामः। किञ्च काव्यस्य सगुणत्वविशेषणम् अनुपपन्नं, शब्दार्थयोः सगुणत्वविशेषणम् अनुपपन्नं गुणानां रसैकधर्मत्वस्य ये रसस्यांगिनो धर्माः शौर्यादय इवात्मनः इति तेनैव प्रतिपादितत्वात् इति। एतस्य आशयः सम्यक्तया ज्ञातव्यः। गुणस्य लक्षणं मम्मटाचार्येण किम् उक्तं वर्तते इति परिशीलनं कृतवान् विश्वनाथः। विश्वनाथस्य गुणलक्षणं तु अन्यद्वर्तते, तद्वयम् अग्रे पठिष्यामः। मम्मटस्य गुणलक्षणम् अस्ति ये रसस्यांगिनो धर्माः शौर्यादय इवात्मनः उत्कर्षहेतवस्ते स्युः अचलस्थितयो गुणाः इति। तर्हि ये रसस्यांगिनो धर्माः इत्युक्तम् अङ्गिनः रसस्य धर्माः। अङ्गी इत्युक्ते प्रधानः, मुख्यः इति भवति। यथा भारतम् अङ्गी अस्ति। भारतस्य अङ्गानि सन्ति महाराष्ट्रं, कर्णाटकं, हरियाणा राज्यं, गुजरात् राज्यं, सिक्किं राज्यम् एतानि। तर्हि प्रधानं किम् इति अभवत्? इदानीं भारतं प्रधानं, भारतम् अङ्गी, भारतस्य अङ्गानि सर्वाणि राज्यानि। तद्वत् मम्मटाचार्यः किम् उक्तवान् तदस्माभिः इदानीं द्रष्टव्यं। ये रसस्य अङ्गिनो, अङ्गिनः मुख्यस्य रसस्य धर्माः यथा शौर्यादय इवात्मनः। शरीरे आत्मा मुख्यः। आत्मनः अङ्गानि भवन्ति हस्तः, पादः, पुनः अस्माकं वस्त्राणि, पुनः शौर्यं, मूर्खता, यद्यदस्ति तत्सर्वम् अङ्गानि भवन्ति। आत्मा मुख्यः भवति। तर्हि इदानीं विश्वनाथः किं वदति? पश्यतु, मम्मटाचार्यः काव्यलक्षणे उक्तवान्
सगुणौ शब्दार्थौ काव्यम् इत्युक्ते गुणसहितौ शब्दार्थौ गुणयुक्तौ शब्दार्थौ काव्यम् इति। पुनः यदा गुणस्य लक्षणं वदति तदानीं काव्ये मुख्यः रसः इति वदति। रसस्य अङ्गं भवति गुणः इति सः एव अङ्गीकरोति। एवं चेत् यः मुख्यः अंशः अस्ति सः वक्तव्यः, अमुख्यः अंशः न वक्तव्यः इति वदति। तदेव किञ्च शब्दार्थयोः सगुणत्वविशेषणम् अनुपपन्नम्। गुणानां रसैकधर्मत्वस्य रसस्य धर्माः बहवः भवन्ति। के? गुणः, अलङ्कारः, रीतिः, दोषः इत्यादयः बहूनि अङ्गानि भवन्ति रसस्य। तेषु किञ्चन अङ्गं भवति गुणः इत्यपि। एवं मुख्यस्य रसस्य किञ्चन अङ्गं भवति गुणः, तं लक्षणे कथम् उक्तवान्? अत एव अग्रे वदति न हि प्राणिमन्तो देशाः इति केनाप्युच्यते इति। अत्र प्राणिनः सन्ति, अतः प्राणिमन्तः देशः इति कोऽपि न वदति। देशे प्रमुखं किम् इति पश्यति। अस्मिन् देशे बहु सम्पत्तिः अस्ति चेत्, सम्पत्तिः एव प्रधाना चेत् सम्पद्भरितः देशः इत्युच्यते। यत्र सम्पत् प्रधाना अस्ति तत्रापि प्राणिनः स्युः। प्राणिनः न भवन्ति यत्र सम्पदस्ति तत्र इति नियमः नास्ति। तत्र विद्यमानम् एकम् अङ्गं दृष्ट्वा अयं प्राणिमान् देशः इति न उच्यते। इतोपि स्पष्टतया वक्तव्यम् इति चेत् भारतं वर्णनीयम्। भारतं कीदृशं? भारते मुख्यः अंशः कः इति पृच्छामः चेत् भारते मुख्यं वर्तते देशः, अस्माकं देशः। अतः अमेरिकादेशतः यः कश्चित् आगच्छति चेत् सः किं वदति? आदौ अहं भारतं गच्छामि इत्येव वदति। अनन्तरं सः भारते हरियाणाराज्यं वा आगच्छेत्, गुजरात् राज्यं वा आगच्छेत्, आन्ध्रप्रदेशं वा आगच्छेत्। परन्तु अमेरिकादेशे स्थित्वा सः किं वदति? यद् अङ्गी अस्ति, अहं भारतं गच्छामि इति मित्रैः सह वदति। यद् मुख्यम् अस्ति तदेव वदति। तद्वत् अत्र रसः मुख्यः अस्ति, गुणः मुख्यः न। गुणः रसस्य अङ्गम्। तर्हि किं वक्तव्यम् आसीत्? सरसौ शब्दार्थौ काव्यम् इति वक्तव्यम् आसीत्, न तु सगुणौ शब्दार्थौ काव्यम्। सामान्यतया अवगतम् इति चिन्तयामि। अत्र ग्रन्थपङ्क्तिषु कुत्रचित् क्लेशः अस्ति। प्रौढया शैल्या प्रतिपादितं विश्वनाथेन। अहं किञ्चित् सरलतया वक्तुं प्रयत्नं कृतवान्। यथा अमेरिकादेशे स्थितः कश्चन अमेरिकादेशस्थं मित्रं यदा वदति तदा अहं मम देशं भारतं गत्वा आगच्छामि इति वदति, न तु पञ्जाब् राज्यं गत्वा आगच्छामि, न तु देहलीं गत्वा आगच्छामि इति। तथा वदति चेदेव तस्य ज्ञानं सम्यक् भवति अमेरिकादेशस्य मित्रस्य इति कृत्वा। लक्षणावसरे एवमेव वक्तव्यम्। यद् प्रमुखम् अस्ति तत् प्रतिपादनीयम्। अतः सरसौ शब्दार्थौ काव्यम् इत्येव वक्तव्यं, न तु सगुणौ काव्यम् इति। तत्र वृत्तौ इतोपि किञ्चित् अस्ति। यौ शब्दार्थौ स्तः तौ रसान् अभिव्यञ्जयन्ति। यतोहि शब्दः अर्थश्च नास्ति चेत् गुणः नास्ति, गुणः नास्ति चेत् रसः नास्ति। यथा भारतम् अस्माकं देशः, भारते विभिन्नराज्यानि न सन्ति चेत् भारतदेशः नास्ति।
एवं रूपेण गुणः नास्ति चेत् रसः नास्ति. अतः शब्दार्थौ गुणाभिव्यञ्जकौ रसाभिव्यञ्जकौ. गुणाभिव्यञ्जकौ गुणः अस्ति इति कृत्वा रसः अस्ति इति वयं चिन्तयामः इति चेत् तथापि वक्तुं न शक्यते. गुणाभिव्यञ्जकशब्दार्थयोः रसोऽस्ति न वा? गुणाभिव्यञ्जकशब्दार्थौ यौ भवतः तत्र तु रसः अस्ति. सः रसः एव प्रधानः विद्यते इति कृत्वा यः प्रधानः सः लक्षणे वक्तव्यः. कथनस्य तात्पर्यम् अत्र एतावदेव. यः प्रधानः अंशः अस्ति सः अंशः काव्यलक्षणे वक्तव्यः इति. तर्हि अत्र एकं मतम् अस्ति काव्यस्य शब्दार्थौ शरीरम् इति. मूलग्रन्थे पश्यन्तु, अयं भागः अत्यन्तं प्रधानः वर्तते. भवन्तः साहित्यशास्त्रस्य अध्ययनम् आरब्धवन्तः, इतोपि बहु अध्ययनं कुर्मः इति चिन्तनं भवतां मनसि वर्तते. अध्ययनस्य अन्तपर्यन्तं साहित्यशास्त्रस्य सारः इति वक्तुं शक्यते. काव्यं किम् इति कश्चन पृच्छति चेत् काव्यं मनुष्यशरीरवत् अस्ति. काव्यस्य विविधानि अङ्गानि मनुष्यशरीरस्य विविधानाम् अङ्गानां संरचना इव सन्ति इति सम्यक्तया वर्णयितुं भवन्तः प्रभवन्ति इति कृत्वा काव्यस्य शब्दार्थो शरीरम् इति यः भागः अस्ति सः भागः भवद्भिः पठनीयः, कण्ठस्थीकरणीयश्च. तर्हि तस्य अर्थं पश्यामः. इदानीं काव्यं मनुष्यशरीरम् इति चिन्तयामः. तर्हि काव्यस्य शब्दार्थो शरीरं रसादिश्चात्मा, गुणः शौर्यादिवत्, दोषः काणत्वादिवत्, रीतयो अवयवसंस्थानविशेषवत्, अलङ्काराः कटककुण्डलादिवत् इति. इदं मतम् इदानीम् अहं यदुक्तवान् तद् प्रायः अर्वाचीनैः इत्युक्ते आधुनिककाले 15 शताब्देः परं 1500 AD अनन्तरं ये विद्वांसः आगतवन्तः साहित्यशास्त्रे तैः सर्वैः अपि अङ्गीकृतं सिद्धान्तितञ्च, इत्युक्ते युक्त्या प्रदर्शितम् इदं कथं समीचीनम् इति. अतः बहु प्राधान्यं बहु माहात्म्यम् अस्य विद्यते. तर्हि काव्यम् इत्युक्ते मनुष्यस्य शरीरवत् इति ज्ञातं. तर्हि मनुष्यवत् इति ज्ञातं. मनुष्यवत् काव्यं. मनुष्ये शरीरं भवति, हस्तः पादः इत्यादयः अवयवाः भवन्ति. ते अवयवाः के काव्ये? काव्यस्य शब्दार्थौ शरीरं. शब्दः अर्थश्च काव्यस्य शरीरम् इत्युच्यते. अतः शब्दः अर्थश्च काव्यस्य शरीरम्. रसादिश्चात्मा. मनुष्ये आत्मा विद्यते, काव्ये आत्मा कः? काव्ये रसादिः आत्मा. रसादिः इत्यनेन आदिपदेन रसा रसाभासा भावा भावाभासा इत्यादयः 8 सन्ति. ते के इति अग्रे वक्ष्यन्ते. ते रसादयः. रसादिश्च आत्मा. एतादृशः रसादिः आत्मा भवति. गुणाः शौर्यादिवत्. आत्मनि स्थिताः गुणाः शौर्यादिवत्. माधुर्यम् ओजः प्रसादः इति गुणः. शौर्यं धैर्यं कारुण्यम् इत्यादयः मनुष्ये भवन्ति. बहिः न दृश्यते. एतस्मिन् कारुण्यम् अस्ति इति बहिः न दृश्यते, एतस्मिन् धैर्यम् अस्ति इति बहिः न दृश्यते, परन्तु आत्मनि गुणः भवति. तद्वत् गुणः शौर्यादिवत्. दोषाः काणत्वादिवत्. काणत्वम् इत्युक्ते एकम् अक्षि यस्य सम्यक् नास्ति, एकेनेव नेत्रेण यः पश्यति सः काणः इत्युच्यते. द्वाभ्यामपि नेत्राभ्यां द्रष्टुं यः न शक्नोति सः अन्धः इत्युच्यते. अतः दोषाः, श्रुतिदुष्टादयः दोषाः सन्ति.
के इति उक्ताः विमृष्टविधेयांशत्वादयः। ते काणत्वादिवत् काणत्वखञ्जत्वादिवत् इत्यपि च उच्यते। कस्यचित् पादः सम्यक् न भवति, कस्यचित् नेत्रं सम्यक् न भवति, एवं दोषाः काणत्वादिवत्। रीतयः अवयवसंस्थानविशेषवत्। मनुष्यः दृश्यं करोति चेत् सुन्दरः दृश्यते, सर्वेपि न ये सम्यक्तया कुर्वन्ति ते। तदानीम् अवयवाः कथं स्थापनीयः? हस्तः शिरसः उपरि स्थापनीयः, हस्तेन पादं स्पृशेत्, एतादृशं भवति रीतिः। अवयवाः इत्युक्ते शब्दार्थौ तत्र तत्र योज्यन्ते, सा भवति रीतिः अवयवसंस्थानविशेषवत्। अलङ्काराः कटककुण्डलादिवत्। कटक इत्युक्ते कर्णे यद्धार्यते कटकम् इत्युच्यते। कुण्डलं कर्णे धार्यते, कटकम् इत्युक्ते हस्ते धार्यते। कङ्कणम् इत्युच्यते, कङ्कणं हस्ते धार्यते। एतानि आभरणानि कुत्र धार्यन्ते? अङ्गेषु धार्यन्ते। एवं शब्दार्थयोः धार्यन्ते। अतः एव शब्दालङ्काराः अर्थालङ्काराः इति भेदः। शब्दार्थो शरीरं खलु काव्यस्य, अतः शब्दालङ्काराः अर्थालङ्काराः इति भेदः। अलङ्काराः उत्प्रेक्षा उपमा रूपकादयः अर्थे धार्यन्ते, अनुप्रास यमकादयः शब्दे धार्यन्ते इति कृत्वा अनुप्रासादयः अलङ्काराः कटककुण्डलादिवत् भवन्ति। इदानीं भवतां कल्पना स्यात्, काव्यम् इत्युक्ते किं? मनुष्येन तुल्यं विद्यते। मनुष्ये यथा आत्मा अस्ति तथा रसः, यथा शौर्यम् अस्ति तथा गुणाः, यथा कारणत्वम् अस्ति तथा दोषाः, यथा कटककुण्डलम् अस्ति तथा अलङ्काराः, यथा अवयवसंस्थापनम् अस्ति तथा रीतयः इति। यथा शरीरम् अस्ति तथा शब्दार्थौ इति सामान्यपरिचयः भवतां जातः। अतः यः मुख्यः अस्ति सः लक्षणे वक्तव्यः, गुणः तु मुख्यः न मुख्यः भवति रसः इति कृत्वा सगुणौ शब्दार्थौ काव्यम् इति वक्तुं न शक्यते इति विश्वनाथाचार्यः वदति। अग्रे पुनः मम्मटाचार्यस्य लक्षणे अनलङ्कृति पुनः क्वापि अनलङ्कृति शब्दार्थौ तत् इति अस्ति। अस्य कः अभिप्रायः? शब्दार्थौ कीदृशौ भवेतां? सर्वत्र सालङ्कारौ, शब्दार्थयोः अलङ्कारः स्यात्। स्फुटालङ्कारः वा अस्फुटालङ्कारः वा स्यात् शब्दार्थयोः इति मम्मटलक्षणस्य विवरणावसरे मया उक्तम्। एतेनेव अनलङ्कृति पुनः क्वापि इति यदुक्तं तदपि परास्तम् इति विश्वनाथः वदति। सगुणौ शब्दार्थौ काव्यम् इति खण्डनस्य या युक्तिः उपयुक्ता सा एव युक्तिः अनलङ्कृति पुनः क्वापि इत्यस्य खण्डनेऽपि उपयुज्यते। कथम्? अलङ्कारः काव्ये प्रधानः न, काव्ये प्रधानस्तु रसः, रसस्य अङ्गं भवति अलङ्कारः। एवम् अनलङ्कृति पुनः क्वापि इति लक्षणे वक्तुमेव न शक्यते, सरसौ शब्दार्थौ इत्येव वक्तव्यम् इति कथनेन अनलङ्कृति पुनः क्वापि इत्यस्य अपि खण्डनं समाप्तं भवति इति। पुनश्च मम्मटाचार्यः अनलङ्कृति पुनः क्वापि इत्यत्र अस्फुटालङ्कारः कुत्र भवति काव्ये इत्यस्य किञ्चन उदाहरणं ददाति। अस्फुटालङ्कारः अत्र अस्ति इति, तस्य अपि खण्डनं विश्वनाथः करोति। मम्मटाचार्यः यत् पद्यं काव्यप्रकाशे अस्फुटालङ्कारत्वेन उदाहरति, अस्फुटालङ्कारः अस्मिन् पद्ये अस्ति इति वदति, तस्मिन् पद्ये अस्फुटालङ्कारः न स्फुटालङ्कारः अस्ति इति प्रतिपादयति। तत्पद्यं किं? तत्र कः अलङ्कारः? मम्मटाचार्येण कथम् अस्फुटालङ्कारः इत्युक्तं, पुनः विश्वनाथः तत् कथं खण्डयति इति च वयम् अग्रिमकक्षायां द्रक्ष्यामः। मधुरभाषा संस्कृतं, मृदुलभाषा संस्कृतं,
मृदुल मधुर मनोहरामृततुल्य भाषा संस्कृतम्